नमस्ते। समृद्धि वार्ताः श्रूयन्तां। प्रवाचकः डॉक्टर मारार्जी। निजरथ्यासु यानापख्याते पतितानां केन्द्रसर्वकारेण निर्दिष्ट आतुरालयेषु निःशुल्कं चिकित्सापद्धतिः आविष्कृतवान्। एतदर्थं सार्धलक्षरूप्यकाणि सौजन्यरूपेण सर्वकारः ददाति। एकवाराभ्यन्तरे एव चिकित्सार्थं निर्दिष्ट आतुरालयेषु गच्छेत्। आयुर्वित्तमानदण्डं विना एव सर्वेपि अर्हाः भवन्तीति केन्द्रसर्वकारः न्यवेदयत्। राप्पर् गायकस्य वेडस्य व्याघ्रदन्तविषये कोडनाड् वनमेखला अधिकारी अधीश् नामधेयं स्वस्थानात् परिनिवर्तितम्। मलयाറ്റूर् वनमेखलायाः बहिरेव अस्य नूतनस्थानमिति कथ्यते। वेडस्य श्रीलङ्काबन्धमस्तीति अस्थिरीकरणवार्ता माध्यमानां पुरतः सः प्रस्तावयामास। पूर्ण अन्वेषणात् पूर्वं प्रस्तावनाविषये जागरूकता न कृतवान् इति वनमन्त्री प्रस्तावितवान् च। धन्यवादः।